Sarvesham Swagatam. Hello, friends. In the previous lesson, we learned about Pashavaha, animals in Sanskrit. In today's lesson, let's recall them. So, let's do an exercise. Abhyasaha in Sanskrit. Do you remember? Etat kim? Etat kim? Etat ushtraha. Ushtraha. Etat kim? Etat kim? Etat धेनुः. धेनुः. एतत् किम्? एतत् किम्? एतत् वराहः. वराहः. एतत् किम्? एतत् किम्? एतत् सिंहः. सिंहः. एतत् किम्? एतत् किम्? एतत् मधुकरः. मधुकरः. एतत् किम्? एतत् किम्? एतत् कुक्कुरः. कुक्कुरः. एतत् किम्? एतत् किम्? एतत् खगः. खगः. Any bird in general that can fly. एतत् किम्? एतत् किम्? एतत् वानरः. वानरः. एतत् किम्? एतत् किम्? एतत् अश्वः. अश्वः. एतत् किम्? एतत् किम्? एतत् अल्लूकः. अल्लूकः. एतत् किम्? एतत् किम्? एतत् शृगालः. शृगालः. A fox. एतत् किम्? एतत् किम्? एतत् गजः. गजः. एतत् किम्? एतत् किम्? एतत् शुकः. शुकः. A parrot. एतत् किम्? एतत् किम्? एतत् व्याघ्रः. व्याघ्रः. एतत् किम्? एतत् किम्? एतत् हंसः. हंसः. एतत् किम्? एतत् किम्? एतत् उलूकः. उलूकः. एतत् किम्? एतत् किम्? एतत् मत्स्यः. मत्स्यः. एतत् किम्? एतत् किम्? एतत् वृकः. वृकः. A wolf. एतत् किम्? एतत् किम्? एतत् चषकः. चषकः. एतत् किम्? एतत् किम्? एतत्
मेषः मेषः एतत् किम् एतत् किम् एतत् नक्रः नक्रः It can be either crocodile or alligator. एतत् किम् एतत् किम् एतत् सर्पः सर्पः एतत् किम् एतत् किम् एतत् कूर्मः कूर्मः एतत् किम् एतत् किम् एतत् मयूरः मयूरः एतत् किम् एतत् किम् एतत् पिपीलिका पिपीलिका So that's all, friends, for today. So if you didn't learn these words, watch my previous lesson. And I will see you in the next video with some new words. Dhanyavadaha. Please do subscribe and share the video. Thank you.